हस्तौ प्रक्षालन मंत्र पुष्पांजलि। ॐ मा जत्नेन जत्न्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाम् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। गङ्गातरङ्गरमणीयजटाकलापम् गौरी निरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम्। गङ्गा गङ्गे प्रियभूया पूजनानं सतीरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणं परमेश्वरे। चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि। प्रदक्षिणा। ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणाः तीखागोसहस्रयोजने वदन्वानि तन्मसे। नमः सर्वहितार्थाय जगदाधारहेतवे साष्टाङ्गोऽयं प्रणमस्ते प्रयत्नेन मया कृता। अन्यथा शरणं नास्ति, त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरे। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्ति पुण्योऽहं तव पूजनाम्। हस्ते जलं गृहीत्वा अनेन कृतार्चनेन पूजनेन मातेश्वरि गङ्गादेवी पूजनं प्रीयतां न मम। सत्या सन्तु यजमानस्य कामाः। बोले गंगा माता के जय। नमः पार्वती पतये। हर।